श्वेतचूर्णं मन्दारमल्लिकरवीरसम्भवं कर्पूरपाटीरसुवासितं सितं श्रीश्वेतचूर्णं विधिना समर्पितं प्रत्यात्वमङ्गे कुरु विष्णुवल्लभे। रक्तचूर्णं प्रत्युषकालार्कमयूखसन्निभं जातिफलेला गरुडासुवासितं श्रीरक्तचूर्णं मनसा मया अर्पितं प्रीत्या त्वमङ्गे कुरु विष्णुवल्लभे। सिन्दूरं मध्याह्नचण्डार्कमरीचिसन्निभं विघ्नेश्वर श्री हनुमत् बहुप्रियं सिन्दूरचूर्णं मनसा मया अर्पितं प्रीत्या त्वमङ्गे कुरु विष्णुवल्लभे। हरिद्रा हरिद्रुमोत्था मतिपीतवर्णां सुवासितां चन्दनपारिजातेः अनन्यभावेन समर्पितान्ते मातर्हरिद्रा मुररे कुरुष्व। पुष्पमालिकां महा मन्दाम पुष्पमालिकां पुष्पो गेदर्यो तयन्ते हे सतत परिचलत कान्तिकल्लोलजालेः कुर्वाण मज्जदन्तः कर्णविमलतां शोभितेव त्रिवेणी मुक्ताभिः पद्मरागैर्मरकतमणिभिर्निर्मिता दीप्यमानैर्नित्यं हारत्रयितं भगवति कमले गृह्यतां कण्ठमध्ये। पुष्पमालिकां समर्पयामि। धूपं महा लाक्षा सम्मिलितेः सीताम्रसहितेः श्रीवाससं मिश्रितेः कर्पूराकलितेः सीतामद्युतेर्गोसर्पिषा आलोडितेः श्रीखण्डागरुगुग्गलप्रभृतिभिर्नानाविधैर्वस्तुभिर्धूपं ते परिकल्पयामि जननी त्वं धूपमङ्गे कुरु। दीपकं दर्शयामि। रत्नालङ्कृतहेमपात्र निहितैर्गोसर्पिषा दीपितैर्दीपैर्दीर्घगतरान्धकारभिदुरैर्बालार्ककोटिप्रभैः आताम्रज्वलदुज्ज्वलद् नगनवरत्नप्रदीपैः सदा मातस्त्वामहमादरादनुदिनं नीराजयां योच्चकेः। नैवेद्यं निवेदयामि। जलं गृहीत्वा चतुर्विधानं सकृतं सुवर्णपात्रे मया देवी समर्पितं तत् सविज्यमाना अमरवृन्दके स्वं जुकस्व मातर्दयया अवलोकयः। नैवेद्यं समर्पयामि। ग्रासमुदां प्रदर्शयतः। हस्ते जलं दद्यात्। नमस्ते देवदेवेशि सर्वसतृप्तिकरं परम् अखण्डानन्दसम्पूर्णे गृहाण जलमुत्तमं जलं समर्पयामि। अन्तःपटं धृत्वा पठेतः। ब्रह्मेशाद्यैः सरसमभितः सुपविष्टैः समन्तात् सिञ्जद् बालव्यजननिकरैर्विज्यमाना सखीभिः नर्मं क्रीडाप्रहसनपरान् पङ्क्तिभोक्तॄन् हसन्ति। भुनक्ते पात्रे कनकघटिते षड्रसा न देवदेवी। शालीभक्तं सुपक्वं शिशिरकरसितं पायसापूपसूपं लेह्यं पेयं च चोष्यं शीतममृतफलं घारिकाद्यं सुखाद्यम् आज्यं प्राज्यं सुभोज्यं नयनरुचिकरं राजिकेलामरीचेः स्वादीय शाकराजि परिकर म्रमृताः रजोषं जुखस्व। अत अन्तपुट दत्त्वा नैवेद्यं निवेदयामि। मातस्त्वां दधिदुग्धपायस महाशाल्यान्नसीताल्लिका सूपापूपसिताग्रतेः सवटकेः संक्षुद्ररम्भाफलेः एलाजीरकहिङ्गु नागरनिशा कौस्तुम्बरेः संस्कृतेः शाकेः शाकयुतेः सुधाधिकरसेः सन्तर्पयाम्यर्पितेः सापूपसूपदधिदुग्धसीताग्रतानि सुस्वादुभक्ष्य परमान्नपुरः सराणि कशोकालसन्मरीचजीरकबालिकानि भक्ष्याणि भक्ष्य जगदम्ब मया अर्पितानि। आचमनीयं गङ्गोत्तरी वेगसमुद्भवेन सुशीतलेनाति मनोहरेण। त्वं पद्मपत्राक्षि मया अर्पितेन शङ्खोदकेनाचमनं कुरुष्व। आचमनीयं समर्पयामि। पूर्वापोषाणं क्षीरमेतदिदमुत्तमोत्तमं प्राञ्जमाज्यमिदमुज्झ वलं मधु मातरे तदमृतोपमतवया सम्भ्रमेण परिपीयतां मुहुः। पूर्वापोषाणं समर्पयामि। जलं अतिशीतमुषिरवासितं तपनीयोपवने निवेदितं पटपूतमिदं जितामृतं शुचि गङ्गामृतमम्ब पीयतां। जलं समर्पयामि। उत्तरापोषाणं निहारहारं वनसारसारं कल्पितानेकसुगन्धिभारं शीताम्बु जम्बु नदपात्रवर्ति पीत्वा हि दुर्गेश वरिपीयतां तत्। उत्तरापोषणं समर्पयामि। करोर्धनार्तेः उष्णोदकेः पाणियुगं मुखं च प्रक्षाल्य मातः कलद्योतपात्रे कर्पूरमिश्रेण सकुङ्कुमेन हस्तो समुद्वर्तय चन्दनेन करोर्धनार्थे चन्दनं समर्पयामि। ताम्बूलं कर्पूरेण युक्तैर्लवङ्गसहितैः कङ्कोलचूर्णान्वितैः स्वादुक्रमुकैः सगोरखदिरैः सुस्निग्धजातिफलैः मातकितकपत्रकेन्दुरुचिभिः ताम्बूलवल्लीदले सानन्द मुखमण्डने यमतुलं ताम्बूलम् अङ्गीकुरु। एलालवङ्गादि समन्वितानि कङ्कोलकर्पूरसम्मिश्रितानि ताम्बूलवल्लीदलसंयुतानि पुगानि ते देवी समर्पयामि। ताम्बूलं समर्पयामि। दक्षिणामहम् अत बहुमणिमिश्रे मौक्तिके स्वाविकीर्य त्रिभुवन कमनीये पूजयित्वा च वस्त्रैः मिलितविविधमुक्तैर्दिव्यलावण्ययुक्तां जननी कनकवृष्टिं दक्षिणां ते अर्पयामि। दक्षिणां समर्पयामि। आरार्तिक्यं महा।